संस्कृते यद्यपि श्लोकादीनां रचना प्रारम्भतः भवति, अधुनातने आधुनिकविधौ अपि कवयः लिखन्तः सन्ति। अत्र अहम् एकां गज्जलिकां, गजल इति, संस्कृतेपि केचन लिखन्तः सन्ति। अहम् एकां पूर्वं गजल प्रस्तौमि। शनैः शनैः पीडार्णवैव जायते धुना शनैः शनैः, पीडार्णवैव जायते धुना शनैः शनैः, करुणा कथैव भासते धुना शनैः शनैः, विषवृक्षपुष्पितोऽद्य कथं नन्दने वने, मधुमाधवः कषायते धुना शनैः शनैः, पीडा न वैव जायते धुना शनैः शनैः, वदनानि चिक्कणानि सज्जितानि सर्वथा, वदनानि चिक्कणानि सज्जितानि सर्वथा, चित्तं ननु कलुषायते धुना शनैः शनैः, चित्तं ननु कलुषायते धुना शनैः शनैः, पीडा न वैव जायते धुना शनैः शनैः, यातास्तपोधना यशोधना क्व ज्ञायताम्, यातास्तपोधना यशोधना क्व ज्ञायताम्, कलनं यथारणायते धुना शनैः शनैः। युगस्य प्रभावः, महिमा कलेरयन्तु सर्वत्र दृश्यते, महिमा कलेरयन्तु सर्वत्र दृश्यते, बकोऽपि च हंसायते धुना शनैः शनैः, पीडा न वैव जायते धुना शनैः शनैः, करुणा कथैव भासते धुना शनैः शनैः। इदानीम् एकां सरसां गीतिं प्रस्तौमि। लघीयसी गीति, कश्चन कविः सम्पूर्णां निशां जागरन् व्यतीतं करोति, जागृतः। कविः किं किं चिन्तयति, तस्य चिन्तने लोकः, जीवनं, समाजः सर्वम् अत्र दृश्यते। अतीतासिता शर्वरी मन्दमन्दम्, अतीतासिता शर्वरी मन्दमन्दम्, अतीतासिता शर्वरी मन्दमन्दम्, शरदियाहिता पङ्करी मन्दमन्दम्, कस्य दोषो न जाने पृच्छानि कम्, कस्य दोषो न जाने पृच्छानि कम्, तटे मज्जिता मे तरी मन्दमन्दम्, तटे मज्जिता मे तरी मन्दमन्दम्, अतीतासिता शर्वरी मन्दमन्दम्। कथं लोकस्य अनुभवः, सिञ्चिता स्वस्य स्वेदेन रक्तेन या, क्षीयमाणेव सा वल्लरी मन्दमन्दम्, क्षीयमाणेव सा वल्लरी मन्दमन्दम्, अतीतासिता शर्वरी मन्दमन्दम्।
याचना नाम हो, वेदना नाम हो, याचना नाम हो, वेदना नाम हो। निश्चिता निष्ठुरा दिनचरी मंद मंदम, निश्चिता निष्ठुरा दिनचरी मंद मंदम, अतीता सिता शर्वरी मंद मंदम। विडंबना, सागर की तटे पिपासा। शुष्क कंठोस्म्यहम् हंत सागर तटे, शुष्क कंठोस्म्यहम् हंत सागर तटे। वेदना कीलिता वैखरी मंद मंदम, वेदना कीलिता वैखरी मंद मंदम। श्वेद सिक्ते श्लथे वेपमाने गते, श्वेद सिक्ते श्लथे वेपमाने गते। कांक्षिता कापि कादंबरी मंद मंदम, कांक्षिता कापि कादंबरी मंद मंदम, अतीता सिता शर्वरी मंद मंदम। शरदिया हिता पंकरी मंद मंदम, पाण्ये का समलंकरोति पुरुषम्, या संस्कृता धार्यते क्षीयन्ते खलु भूषणानि सततम्, वाग्भूषणम् भूषणम्।